भागवतस्तुतिः रुद्रस्तुतिः। श्रीरुद्र उवाच। यूयं वेदिशतः पुत्रा विदितं वश्चिकीर्षितम् अनुग्रहाय भद्रं व एवं मे दर्शनं कृतं। यः परं ब्रह्म साक्षात् त्रिगुणाजीवसंज्ञितात् भगवन्तं वासुदेवं प्रपन्नः स प्रियो हि मे। स्वधर्मनिष्ठशतजन्मभिः पुमान् विरिञ्चतामेति ततः परं हि माम् अव्याकृतं भागवतोऽथ वैष्णवं पदं यथाहं विबुधाः कलात्यये। अथ भागवता यूयं प्रियास्थ भगवान् यथा न मद्भागवतानां च प्रेयान् अन्योऽस्ति कर्हिचित्। इदं विविक्तं जप्तव्यं पवित्रं मङ्गलं परं निःश्रेयसकरं चापि श्रूयतां तद्वदामि वः। मैत्रेय उवाच। इत्यनुक्रोशहृदयो भगवान् आहतान् शिवः बद्धाञ्जलीन् राजपुत्रान् नारायणपरो वचः। श्रीरुद्र उवाच। जितं त आत्मविद्धुर्य स्वस्तये स्वस्तिरस्तु मे। भवता राधसाराद्धं सर्वस्मा आत्मने नमः। नमः पङ्कजनाभाय भूतसूक्ष्मेन्द्रियात्मने वासुदेवाय शान्ताय कूटस्थाय स्वरोचिषे सङ्कर्षणाय सूक्ष्माय दुरन्धायान्तकाय च नमो विश्वप्रबोधाय प्रद्युम्नायान्तरात्मने नमो नमो अनिरुद्धाय ऋषिकेशेन्द्रियात्मने नमः परमहंसाय पूर्णाय निभृतात्मने स्वर्गापवर्गद्वाराय नित्यं चिषते नमः। नमो हिरण्यवीर्याय चातुर्होत्राय तन्तवे नम ऊर्जैषेत्रय्याः पतये यज्ञरेतसे तृप्तिदाय च जीवानां नमः सर्वरसात्मने सर्वसत्त्वात्मदेहाय विशेषायस्तवीयसे नमस्त्रैलोक्यपालाय सह ओजोबलाय च अर्थलिङ्गाय नभसे नमोऽन्तर्बहिरात्मने नमः पुण्याय लोकाय अमुष्मै भूरिवर्चसे प्रवृत्ताय निवृत्ताय पितृदेवाय कर्मणे नमो धर्मविपाकाय मृत्यवे दुःखदाय च नमस्त आशिषामीश मनवे कारणात्मने नमो धर्माय बृहते कृष्णायाकुण्ठमेधसे पुरुषाय पुराणाय साङ्ख्ययोगेश्वराय च शक्तित्रयसमेताय मीडुषेऽहं कृतात्मने चेत आहूतिरूपाय नमो वाचो विभूतये दर्शनं नोदिदृक्षूणां देहि भागवतार्चितं रूपं प्रियतमं स्वानां सर्वेन्द्रियगुणाञ्जनं स्निग्धप्रावृड्गणश्यामं सर्वसौन्दर्यसङ्ग्रहं चार्वायतचतुर्बाहुं सुजातरुचिराननं पद्मकोशपलासाक्षं सुन्दरभ्रूसुनासिकं सुद्विजं सुकपोलास्यं समकर्णविभूषणं प्रीतिप्रहसितापाङ्गमलकैरुपशोभितं लसत्पङ्कजकिञ्जल्कदुकूलं मृष्टकुण्डलं स्फुरत्किरीटवलयहारनूपुरमेखलं शङ्खचक्रगता पद्मं मालामन्युत्तमर्धिमत् सिंहस्कन्दद्विषो बिभ्रत् सौभगग्रीवकौस्तुभं श्रियानपायिन्या क्षिप्त निकषाश्मोरसोल्लसत्। पूररेचकसंविघ्नवलिवल्गुदलोदरं प्रतिसङ्ग्रामयद्विश्वं नाभ्यावर्तकबीरया। श्यामश्रोण्यतिरोचिष्णुदुकूलस्वर्णमेखलं समचार्वङ्घ्रिजङ्घोरुनिम्नजानुसुदर्शनं पदाशरत्पद्मपलाशरोषि च नखत्युभिर्नोऽन्तरगं विदुन्वता प्रदर्शयस्वीयमपास्तसाध्वसं पदं गुरो मार्गगुरुस्तमोजुषाम्। एतद्रूपम् अनुध्येयमात्मशुद्धिमभीप्सतां यद्भक्तियोगो भयतः स्वधर्मम् अनुतिष्ठतां भवान् भक्तिमता लभ्यो दुर्लभः सर्वदेहिनां स्वाराज्यस्याप्यभिमत एकान्तेनात्मविद्गतिः। तं दुराराध्यमाराध्य सतामपि दुरापया एकान्तभक्त्या को वाञ्छेत् पादमूलं विना बहिः। यत्र निर्विष्टमरणं कृतान्तो नाभिमन्यते विश्वं विध्वंसयन् वीर्यशौर्यविस्फूजितभ्रुवा क्षणार्धेनापि तुलयेन स्वर्गं नापुनर्भवं भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः। अतानकाङ्घ्रेस्तव कीर्तितीर्थयोः अन्तर्बहिस्नानविधूतपाप्मनां भूतेष्वनुक्रोशसुसत्त्वशीलिनां स्यात्सङ्गमोऽनुग्रह एष नस्तव। यस्य चित्तं बहिरर्थविभ्रमं तमो गुहायां च विशुद्धमाविशत्। यद्भक्तियोगानुगृहीतमञ्जसा मुनिर्विचष्टे ननु तत्र ते गतिं। यत्रेदं व्यज्यते विश्वं विश्वस्मिन्नवभाति यत् तत्त्वं ब्रह्म परं ज्योतिराकाशमिव विस्तृतं। यो माययेदं पुरुरूपयासृजत् बिभर्ति भूयः क्षपयत्यविक्रियः। यद्भेदबुद्धिः सदिवात्मदुस्थया तमात्मतन्त्रं भगवन् प्रतीमहि। क्रियाकलापैरिदमेव योगिनः श्रद्धान्विताः साधु यजन्ति सिद्धये। भूतेन्द्रियान्तःकरणोपलक्षितं वेदे च तन्त्रे च त एव कोविदाः। त्वमेक आद्यः पुरुषः सुप्तशक्तेस्तया रजःसत्त्वतमो विभिद्यते। महानहं खं मरुदग्निवाधराः सुरर्षयो भूत गणा इदं यतः। सृष्टं स्वशक्त्येतमनुप्रविष्टश्चतुर्विधं पुरमात्मांशकेन। अतो विदुस्तं पुरुषं सन्तमन्तर्भुङ्क्ते ऋषिकैर्मधुसारगं यः। स एष लोकानतिचण्डवेगो विकर्षसि त्वं खलु कालयानः। भूतानि भूतैरनुमेयतत्त्वो गणावलिर्वायुरिवाविषह्यः। प्रमत्तमुच्चैरिति कृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसं। त्वमप्रमत्तः सहसाभिपद्यसे क्षुल्लेलिहानो हिरिवाकुमन्दकः। कस्त्वत्पदाब्जं विजहाति पण्डितो यस्तेवमानव्ययमानखेतनः। विशङ्कयास्मद्गुरुरर्चति स्म यद् विनोपपत्तिं मनवश्चतुर्दश। अत त्वमसि नो ब्रह्मन् परमात्मन् विपश्चितां विश्वं रुद्रभयत्वस्तम् अकुतश्चिद्भयागतिः। इदं जपत भद्रं वो विशुद्धा नृपनन्दनाः स्वधर्मम् अनुतिष्ठन्तो भगवत्यर्पिताशयाः। तमेवात्मानमात्मस्थं सर्वभूतेष्ववस्थितं पूजयध्वं गृणन्तश्च ध्यायन्तश्चासकृद्धरीं। योगादेशम् उपासाद्य धारयन्तो मुनिव्रताः समाहितधियः सर्व एतदभ्यसदातृताः। इदमाह पुरस्माकं भगवान् विश्वश्रुत्पतिः भृग्वादीनाम् आत्मजानां शुश्रूषुः संशुश्रूषतां ते वयं नोदिताः सर्वे प्रजा सर्गे प्रजेश्वराः। अनेन ध्वस्ततमसः शुश्रूष्मो विविधाः प्रजाः। अतेदं नित्यदा युक्तो जपन्नवहितः पुमान् अचिराश्रेय आप्नोति वासुदेवपरायणः। श्रेयसामिह सर्वेषां ज्ञानं निःश्रेयसं परं सुखं तरति दुष्पारं ज्ञाननव्यसनार्णवं। य इमं श्रद्धया युक्तो मद्गीतं भगवत्स्तवम् अधीयानो दुराराध्यं हरिमाराधयत्यसौ विन्दते पुरुषोमुष्माद्यत्यदिच्छत्यसत्वरम्। मद्गीतगीतात् सुप्रीता श्रेयसाम् एकवल्लभात् इदं यः कल्य उत्थाय प्राञ्जलिश्रद्धयान्वितः शृणुया श्रावयेन्मर्त्यो मुच्यते कर्मबन्धनैः। गीतं मयेदं नरदेवनन्दनाः परस्य पुंसः परमात्मनस्तवं जपन्त एकाग्रधियस्तपो महत् चरत्वमन्ते तत आप्स्यतेप्सितम्। इति ஸ்ரீ ருத்ரஸ்துதிஹ சமாப்தம். இதோட அர்த்தத்தை சுருக்கமாக பார்க்கலாம். பர்ஹிஷிதனோட புதல்வர்கள் பிரச்சேதசுகள். பகவான் நாராயணனை அடைக்கலமாக பற்றியவன் யாரோ அவனே எனக்கு பிரியமானவன் என்று ருத்ரர் கூறுகிறார். பகவான் வாசுதேவர் எல்லா உலகங்களுக்கும் தலைவர், ஸ்வயம் பிரகாசர், சங்கர்ஷனரும் அவரா. அப்படி சுவாமியோட பெருமைகளை வரிசையாக சொல்லின்னு வரார். பித்ரு தேவதைகளுக்கு அன்னமாக இருக்கார். தேவர்களுக்குரிய அன்னமாகவும் மூன்று வேத ரூபமாகவும் இருக்கின்ற பெருமாளுக்கு நமஸ்காரம். எல்லா கர்மங்களுக்கும் உரிய பயனை அளிப்பவர் தாங்கள்தான். அப்புறமா பெருமாளோட அந்த உருவத்தை வர்ணனை பண்ணுறார். பகவானை அடையிறது பக்தி யோகம்தான் சிறந்தது அப்படின்னு சொல்கிறார் ருத்ரர். பகவானை வணங்குற சாதுக்கள் கூட இருக்கிறது தான் எப்போதுமே தனக்கு வேண்டும் அப்படின்னு சொல்கிறார். தாங்கள் தான் பரபிரம்மம், தாங்கள் ஆகாயம் போல எங்கொரு கேள் ஒளிமயமானவர் அப்படின்னு சொல்கிறார். தாங்கள் தான் ஆதி புருஷர், உங்கள்கிட்டேருந்து தான் இந்த உலகமே தோன்றியது அப்படின்னு சொல்கிறார். இந்த உலகத்தை படைக்கிறது, காக்கிறது, அழிக்கிறது எல்லாமே நீங்கள் தான். அப்படிப்பட்ட பகவானை நீங்கள் ஸ்துதித்து பூஜை பண்ணுங்கோ. இப்போ நான் உங்களுக்கு யோகாதேசம் அப்படின்ற ஒரு ஸ்துதி பற்றி சொன்னேன் இல்லையா, அந்த ஸ்துதியை மனசில் அப்படியே வச்சுட்டு பயிற்சி செஞ்சு வந்தேன்னா நிச்சயமாக நீங்கள் பகவானை அடையலாம். யார் ஒருத்தன் இந்த ஸ்துதியை மனசில் வச்சுண்டு மனசு அலப்பாயாமல் பக்தியில் ஈடுபடுறானோ அவன் கண்டிப்பாக பகவானை அடைகிறான். வெடி ஓரையில் ரெண்டு கை கூப்பி ஸ்ரத்தையோடு இதை கேட்பவன் சொல்பவன் எல்லாருமே இந்த உலகையில் கர்மபந்தங்களிலிருந்து விரைவில் விடுபடுகிறார்கள். ஸோ நீங்கள் இதை கேட்டுண்டேள், இதை மன ஒருமையோடு ஜபித்தபடி தவம் பண்ணுங்கோ அப்படின்னு ருத்ரர் பிரச்சேதஸ்களுக்கு பகவானோட ஸ்துதியாக சொல்கிறாரு. தன்யவாதக. ஜெய் ஸ்ரீ கிருஷ்ணா. ராம் ராம்.